ఓం శ్రీమాత్రే నమః. ఉమాసహస్రం ద్వాదశస్తబకః. శర్వధైర్యగుణశాతసస్త్రికా శంభరారిజయకేతుపట్టికా మందహాసకలికా మదాపదం పర్వతేంద్రదుహితుర్వ్యపోహతు ముక్తభోగికటకేన పాణినా ముగ్ధగాత్రిపరిగృహ్యతే కరం ఏకదా శశికిశోరశేఖరः సంచచార రజతాద్రిభూమిషు తస్య తత్ర పరితః పరిభ్రమన్ వల్లభాం వకులపుష్పచుంబినీం పార్వతీ త్వదలకోపమద్యుతిః చంచరీకతరుణో మనోధునోత్ ప్రేయసీం చపలచారులోచనాం ఉల్లిఖన్ వపుషి శృంగకోటినా त्वद्विलोकितनिभैर्विलोकितैः धूर्जटेरमदयन्मनो मृगः मञ्जुकुञ्जभवनानि मालती पुष्परेणुसुरभिः समीरणः पेशला च पिकबालकाकली मोहमीश्वरि हरस्यते निरे अग्रतः कुसुमशोभिता लताः पार्श्वतस्त्वमगपालबालिके सर्वतो मदनसिञ्जिनी ध्वनिर्धीरता कथमिवास्य वर्तताम् कीरकूजितसमाकुले वने शम्भुमम्ब तव पार्श्ववर्तिनम् आजघानमकरध्वजः शरैः अर्धयन्त्यवसरेः शत्रवः ताडितो मकरकेतुना शरैरंसदेशमवलम्ब्य पाणिना एकहायनकुरङ्गलोचना त्वामिदं किल जगादशङ्करः काकलीकलकलं करोत्यसौ बालचूतमधिरुह्य कोकिला वाचमुद्गिरसरोजलोचने गर्वमुन्नतमियं विमुञ्चतु पुल्लकुन्दमकरन्दवाहिनो मल्लिकामुकुलधूलिधारिणः कम्पयन्ति शिशवः समीरणाः पल्लवानि हृदयं च तन्विमे वर्णनेन हृतचक्षुषश्रियः सुप्रसन्नमधुराकृतीनि ते अङ्गकानि दयिते भजेर्भखस्वेदबिन्दुहरणेन वानिलः तावदेव मम चेतसो मुदे बर्हमेतदनघाङ्गिबर्हिणः यावदक्षिपथमेष विश्लथो गाहतेन कबरीभरस्तव राघवानधर एष सन्ततं निर्मलद्विजसमीपवर्त्यपि येभिरस्य सहवासतः प्रिये नेषदप्यपगतो निजो गुणः चक्षुषः सुदति ते सगोत्रता कैरवैर्निशिदिने कुशेशयैः कस्यपैरपि वसिष्ठबान्धवैर्भासुपर्वण इव द्विगोत्रिणः अल्पयाप्यतिसमर्थया स्मितज्योत्स्नया गगनगं हरत्तमः केवलं सुवचनामृतं किरच्चन्द्रबिम्बमतुषारमाननम् नित्यमब्जमुखिते परस्परश्लिष्टमश्लथपटीकुटीरगं सर्वरीभयविवर्जितं स्थलीचक्रवाकमिथुनं कुचद्वयं लालिनीयमयि देवमौलिभिः कोमलं चरणपल्लवद्वयं कच्चिदद्रिपुरुहूतपुत्रिकेन स्थलीतुदति कर्कशा तव एवमादिवदति त्रिलोचने त्वन्मुखे लसति मौनमुद्रया आततानजलचारिकेतनो नर्तनं नगमहेन्द्रबालिके देवि ते पुरजितावतंसितः पारिजातकुसुमस्रजाकचः मानसं पुरजितो मुनाहृतं स्मर्यते क्व मलिनात्मना कृतं ब्रह्मचर्यनियमादचञ्चला नायिका यदि लुलायमर्दिनी नायकश्च सुमभानसूदनो वेदकोरतिरहस्यमावयोः लोचनोत्सवविधौ विशारदे वारिदावरणदोषवर्जिते मर्दयत्यपि न भोगतं तमश्यामिकारहितसुन्दराकृतौ भाति शीतकिरणस्तनन्धये प्राणनायकजटाकुटीजुषी
शुभ्रपर्वततटे शुभाङ्गिते सम्मदाय न बभूव कानिशा सन्तु भूषणसुधांशुदीधिति व्यक्तमुग्धमुखशोभयोर्मिधः तानि तानि गिरिजागिरीशयोः क्रीडितानि जगतो विभूतये मोदकादनपरस्य सृष्टये क्रीडितं जननिवां किमप्यभूत् शक्तिभृत्तनयरत्नजन्मने किञ्चिदीश्वरि बभूव खेलनम् माधुरीरसपरिप्लुता इमाः काव्यकण्ठविदुषो रथोद्धताः आदधत्वचलनाथनन्दिनी मानसे कमपि मोदमुत्तमम् इति श्रीभगवान् महर्षि रमणास्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कृत उमासहस्रे 12 स्तबकः समाप्तः। ॐ उमायै नमः। ॐ उमायै नमः। ॐ उमायै नमः। ॐ श्रीमात्रे नमः। जय कामाक्षी।